स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीलस्य यः परः स महेश्वरः राजाधिराजाय प्रसन्यदाहिने समे कामान् कामकामाय मह्यौ कुबेराय वै श्रवणाय ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् अन्तश्चरति भूतेषु गुहायां विश्वभूतयाम् वजत्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः ज्योतिरसोऽमृतं ब्रह्म भूर्भुवस्सु परोम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो देवाय विद्महे परब्रह्मणे धीमहि नो गुरुः प्रचोदयात् नित्यानुष्ठाय विद्महे निराहारिण्ये धीमहि नो गुरुवीरधर्मजः प्रचोदयात्।